नमस्कारं श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री वेगासेतु सूत्रम्। श्रीमान् वेंकटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सुराहृदि। एकं वेगवती मध्ये हस्तिशैलेश दृश्यते उपायफलभावेन स्वयं व्यक्तं परं महः। एकं वेगवती मध्ये हस्तिशैलेश दृश्यते उपायफलभावेन स्वयं व्यक्तं परं महः। ईष्टे गमयितुं पारमेश सेतुरभङ्गुरः यत्र सारस्वतं श्रोतो विश्राम्यति विशृङ्खलम्। जयति जगदेकः सेतुः वेगवती मध्ये लक्षितो देवः। पशमदयः प्रजानां पतितान् संसारजलधिः कल्लोलान् विभातु मे चेतसि विष्णुसेतुः वेगापगा वेगविघातहेतुः। अम्भोजयोने निर्भग्नमासीत् अभङ्गरक्षा हयमेददीक्षा चतुरालन सप्ततन्तुगोप्ता सरितं वेगवतीमसौ निरुन्धन् परिपुष्यति मङ्गलानि पुंसाम् भगवद्भक्तिमतां यथोक्तकाली। श्रीमान् पितामहवधूपरिचर्यमाणः शेते भुजङ्गशयने स महाभुजङ्गः। प्रत्यादिशन्ति भवसञ्चरणं व्रजानां भक्तानुबन्धुर्ययस्य घटाघटानि। पशमिदायनेदव्यापदं पद्मयोनेः श्रितजनपरतन्त्रं शेषभोगेशयानं शरणमुपगतास्मशान्तनिःशेषदोषं शतमगमनिसेतुं शाश्वतं वेगवत्याः। शरणमुपगतानां सोऽयमादेशकाली शमयति परितापं सम्मुखः सर्वजन्तोः। शतगुणपरिणामः सन्निधौ यस्य नित्यं वरवितरणभूमा वारणाधीश्वरस्य। काञ्ची भाग्यं कमलनिलया चेतसोऽभीष्टसिद्धिः कल्याणानां निधिरविकलः कोऽपि कारुण्यराशिः। पुण्यानां नः परिणतिरसो भूषयन् भोगिशय्यां वेगासेतुर्जयति विपुलो विश्वरक्षैकहेतुः। वेगासेतुरिदं स्तोत्रं वेङ्कटेशेन निर्मितं ये पठन्ति जनास्तेषां यथोक्तं कुरुते हरिः। वेगासेतुरिदं स्तोत्रं वेङ्कटेशेन निर्मितं ये पठन्ति जनास्तेषां यथोक्तं कुरुते हरिः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।